मुच्चन मंगलस्तोत्रम। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानं कृपाकरः धरात्मजः पूजौ भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रकृथाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळं रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अंगारेण सदा बुधैः प्रोच्छयत वामपादेन ऋणतस्यादिनश्यति मङ्गलाय नमस्तुभ्यो नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः देवि एतत् कृतानुसन्देहो ऋणकृता धनी न चेत् स्कन्दपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं शान्ति शान्ति शान्ति। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानं कृपाकरः धरात्मजः पूजौ भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रकृथाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळं रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अंगारेण सदा बुधैः प्रोच्छयत वामपादेन ऋणतस्यादिनश्यति मङ्गलाय नमस्तुभ्यो नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः देवि एतत् कृतानुसन्देहो ऋणकृता धनी न चेत् स्कन्दपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं शान्ति शान्ति शान्ति। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानं कृपाकरः धरात्मजः पूजौ भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रकृथाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळं रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अंगारेण सदा बुधैः प्रोच्छयत वामपादेन ऋणतस्यादिनश्यति मङ्गलाय नमस्तुभ्यो नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः देवि एतत् कृतानुसन्देहो ऋणकृता धनी न चेत् स्कन्दपुराणयुक्तं ऋण
ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानं कृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अङ्गारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कलं रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अङ्गारेण सदा बुधैः प्रोच्छयते वामपादेन ऋणतस्यादिनश्यति मङ्गलाय नमस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः देवी एतत् कृता न सन्देहो ऋणकृता धनी न चेत् स्कन्दपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानं कृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अङ्गारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कलं रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अङ्गारेण सदा बुधैः प्रोच्छयते वामपादेन ऋणतस्यादिनश्यति मङ्गलाय नमस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः देवी एतत् कृता न सन्देहो ऋणकृता धनी न चेत् स्कन्दपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानं कृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अङ्गारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कलं रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अङ्गारेण सदा बुधैः प्रोच्छयते वामपादेन ऋणतस्यादिनश्यति मङ्गलाय नमस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः देवी एतत् कृता न सन्देहो ऋणकृता धनी
स्कंदपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकायो सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानकृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अङ्गारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळम् रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अङ्गारेण सदा बुद्धिः प्रोच्छयते वामपादेन ऋणतस्यादि नश्यति मङ्गलाय नमस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हं ऋणं कुर्मः देवी एतत् कृता न सन्देहो ऋणकृता धनी न चेत् स्कंदपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकायो सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानकृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अङ्गारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळम् रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अङ्गारेण सदा बुद्धिः प्रोच्छयते वामपादेन ऋणतस्यादि नश्यति मङ्गलाय नमस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हं ऋणं कुर्मः देवी एतत् कृता न सन्देहो ऋणकृता धनी न चेत् स्कंदपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनमहाकायो सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानकृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अङ्गारकयमश्चैव सर्वरोगप्रहारकः पुष्टः कर्ता च हर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळम् रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अङ्गारेण सदा बुद्धिः प्रोच्छयते वामपादेन ऋणतस्यादि नश्यति मङ्गलाय नमस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हं ऋणं कुर्मः देवी
एतत् कृतानुसन्देहो ऋणकृताधनी न चेत् स्कंदपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मंगलो भूमिपुत्रश्च ऋणहर्ताधनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानकृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगप्रहारकः बुष्टः कर्ता च कर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळम् रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अंगारेण सदा बुधैः प्रोच्छयत वामपादेन ऋणतस्यादि नश्यति मङ्गलाय नमोऽस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः एतत् कृतानुसन्देहो ऋणकृताधनी न चेत् स्कंदपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मंगलो भूमिपुत्रश्च ऋणहर्ताधनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानकृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगप्रहारकः बुष्टः कर्ता च कर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळम् रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अंगारेण सदा बुधैः प्रोच्छयत वामपादेन ऋणतस्यादि नश्यति मङ्गलाय नमोऽस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने हम ऋणं कुर्मः एतत् कृतानुसन्देहो ऋणकृताधनी न चेत् स्कंदपुराणयुक्तं ऋणमोचनमङ्गलस्तोत्रं समाप्तं। शान्ति शान्ति शान्ति। मंगलो भूमिपुत्रश्च ऋणहर्ताधनप्रदः स्थिरासनमहाकाय सर्वकर्मविरोधकः लोहितालोहिताख्यश्च सामगानकृपाकरः धरात्मजः पूजो भूमिजो भूमिनन्दनः अंगारकयमश्चैव सर्वरोगप्रहारकः बुष्टः कर्ता च कर्ता च सर्वकामफलं प्रदः एतानि कुजनामानि प्रवृत्थाय च पठेत् ऋणं न जायते तस्य धनमाप्नोति पुष्कळम् रक्तपुष्पैश्च गन्धैश्च धूपदीपविभिस्तदा मङ्गलं पूजयते भक्ता मङ्गले हानि सर्वदा ऋणरेखा प्रकर्तव्या अंगारेण सदा बुधैः प्रोच्छयत वामपादेन ऋणतस्यादि नश्यति मङ्गलाय नमोऽस्तुभ्यं नमस्ते ऋणऋणे पुत्रपौत्रप्रजायते मङ्गलाय नमो नमः ऋणार्थितं प्रपन्ने
ऋणं कुर्मां देवी एतत् कृतानुसन्देहो ऋणं कृत्वा धनेन चेत् स्कन्दपुराणयुक्तं ऋणमोचनमङ्गलसूत्रं समाप्तं शान्ति शान्ति शान्ति।